इदानीम् अपरस्य बौद्धस्य निराकरणाय अधिकरणं विज्ञानवादी इति बाह्यार्थशून्यत्वम् अभ्युपगच्छति। तत्र बाह्यार्थशून्यत्वम् अभ्युपगच्छति इति अभिप्रेत्य एकः विषयः तत्र अनेकेषु ग्रन्थेषु मीमांसाग्रन्थेषु वा अन्यत्र वा बहुत्र शून्यवादी इत्येव विज्ञानवादिनः अपि अभिधानम् अस्ति। तत् किमर्थं मया उच्यते इत्युक्ते बहुत्र ग्रन्थेषु अन्यथा तत्र शीर्षकं दीयते शून्यवादिनः खण्डनम् इति मत्वा माध्यमिकं मतनिराकरणम् इति लिखन्ति, परन्तु अयुक्तं तत्। प्रायेण बहुषु ग्रन्थेषु शून्यवादिनः साक्षात् निराकरणमेव नास्ति। तत् कथं ज्ञायते इत्युक्ते तत् अव्युत्पन्नैः न ज्ञायते। तत्र यस्तु आह शून्यवादी इति आरभ्यते, परन्तु विज्ञानवादिनां खण्डनं भवति। केन अभिप्रायेण इति चेत् सोऽपि विज्ञानातिरिक्तत्वेन सर्वं शून्यम् इति वदति, तावदेव। एवञ्च बाह्यार्थशून्यवादी इत्यर्थः। विज्ञानात्मना सर्वं सत्यं, बाह्यार्थः इति रीत्या नास्ति इति बाह्यार्थशून्यवादी इत्यभिप्रायेण शून्यवादी इति बहुत्र ग्रन्थेषु व्यवहारः अस्ति, परन्तु बहुभिः तत् न ज्ञायते। तत्र माध्यमिकस्य माध्यमिकमतनिराकरणम् इति शीर्षकं प्रयच्छति। तत् जागरूकतया भवितव्यम् अस्माभिः। तथा न, तत् निराकरणप्रक्रियां दृष्ट्वा ज्ञायते शून्यवादिनः निराकरणमिति। अतः अत्रापि साक्षात् शून्यवादिनः खण्डनमेव नास्ति। आम्, माध्यमिकाः सर्वशून्यवादिनः, तदेव सर्वशून्यवादिना सह सम्भाषणमेव नास्ति भोः, तेन सह सम्भाषणमेव नास्ति, तावदेव। सर्वं शून्यमिति वदतां सकाशे वादार्हो न सः वादार्ह एव न। अतः नाभाव उपलब्धेः। एवं बाह्यार्थवादमाश्रित्य समुदाय अप्राप्त्यादिषु दूषणेषु उद्भावितेषु बाह्यार्थवादमाश्रित्य इत्युक्ते बाह्यार्थः अस्ति इति, बहिः अर्थः वर्तते इति अङ्गीकृत्य कृत्वा चिन्तया इतिवत् तस्य निराकरणं कृतं। कृत्वा चिन्तया इति किमर्थम् इत्युक्ते सः न बौद्धानां मुख्यपक्षः, बाह्यार्थो वर्तते इति पक्षस्तु न मुख्यपक्षः। क्षणिकत्वं स्वीकरोतु, परन्तु बाह्यार्थम् अङ्गीकृत्य तस्य क्षणिकत्वं व्युत्पाद्यते खलु, तदिदं बौद्धानां मुख्यं मतं न इति। मुख्यं मतं तु विज्ञानवाद एव इति अत्रैव उच्यते। बाह्यार्थवादमाश्रित्य समुदाय अप्राप्त्यादिषु दूषणेषु उद्भावितेषु। बाह्यार्थः परमाणुरूपः अस्ति चेदपि तस्य पुञ्जरूपः पुञ्जीभावो न भवति, संहन्तुरभावात् इत्युक्तं। दूषणेषु उद्भावितेषु विज्ञानवादी बौद्धः इदानीं प्रत्यवतिष्ठते इत्युक्ते तत्सर्वं दूषणं सम्यगिति मन्यमानः विज्ञानवादी। भवता यद्यद् दूषणम् उक्तं सत्यमेव, सत्यम्, अत एव मया उच्यते बाह्यार्थो नास्ति इति। बाह्यार्थस्य खण्डनं त्वया यद्यत् कृतं तत्सर्वं मम सम्मतमेव, अत एव बुद्धस्य अयं न मुख्यपक्षः। बाह्यार्थो नास्ति इत्येव। विज्ञानवादी बौद्धः इदानीं प्रत्यवतिष्ठते। केषाञ्चित् किल विनेयाः शिष्याः केषाञ्चित् किल विनेयानां बाह्ये वस्तुन्यभिनिवेशम् आलक्ष्य तदनुरोधेन बाह्यार्थवादप्रक्रिया इयं विरचिता इति। बुद्धेनापि बाह्यार्थसद्भाववादः उपदिष्टश्चेत् किमर्थं मध्यमाधिकारिणां कृते इति। ये तत्र बाह्येषु अर्थेषु अभिनिवेशं न त्यजन्ति, अस्तु बाह्यार्थः अस्ति इति स्वीक्रियतां, क्षणिकम् इति चिन्त्यताम् इति बुद्धेन उपदिष्टं। मध्यमाधिकारिणां मुख्याधिकारिणां कृते सः न। मुख्याधिकारिणां कृते बुद्धेन किम् उपदिष्टं? नासौ सुगताभिप्रायः, सुगतः बुद्धः, सुगतस्य मुख्यः पक्षः अयं न। तस्य तु विज्ञानैकस्कन्धवाद एव अभिप्रेतः। पञ्चस्कन्धी इत्युक्तं खलु, पञ्चस्कन्धाः वर्तन्ते इति। पञ्चस्कन्धाः न वर्तन्ते, विज्ञानस्कन्धः एक एव अस्ति, अन्यत् सर्वं तत्र विज्ञानस्यैव आकारविशेषः इति वक्तव्यम् इति। अयमेव पक्षः मुक्तावल्याम् आत्मवादे समालोचितः।
स्कन्धशब्दस्य पदार्थपर्यायत्वम् इत्युक्तं मया स्कन्धो नाम पदार्थः इत्येव तत् कोऽपि एवं किमपि विग्रहं वदन्ति तस्य अस्तु तस्मिंश्च विज्ञानवादे कथं भवति बुद्ध्यारूढेन रूपेण अन्तस्थ एव प्रमाणप्रमेयफलव्यवहारः सर्वः उपपद्यते सर्वोऽपि बुद्ध्यारूढमात्रेण सिद्ध्यति न तु बहिरस्ति बुद्धौ एव वर्तते इति बुद्धौ वर्तते न तु बहिरस्ति बुद्धौ वर्तते इत्यस्य अर्थः कः इति चेत् बुद्धेरेव आकारविशेषः घटो नाम एवञ्च घटत्वं कुत्र अस्ति घटाकारबुद्धौ एव घटत्वं न तु बहिः एवं परिणामते इत्यपि नास्ति परिणामते इति तु अस्माकं भाषा न वक्तव्या क्षणिकम् एकं विज्ञानम् उत्पद्यमानं किञ्चित् क्षणिकपदार्थः कश्चित् परिणमते इति शब्दः न वक्तव्यः क्षणिकम् एकं विज्ञानं जायते क्षणिकत्वं तु विज्ञाने एव विज्ञानञ्च घटाकारं विज्ञानं चेत् तस्मिन् विज्ञाने एव घटाकारता तस्मिंश्च विज्ञानवादे बुद्ध्यारूढेन रूपेण अन्तस्थ एव प्रमाणप्रमेयफलव्यवहारः सर्वः उपपद्यते सत्यपि बाह्येऽर्थे बुद्ध्यारोहमन्तरेण प्रमाणादिव्यवहार अनवतारात् पश्यन्तु बाह्यः अर्थः वर्तते इति स्वीकारेपि बुद्ध्यारोहं विना किमपि व्यवहारो न भवति खलु यद् बुद्ध्यारूढं बुद्धौ आरूढं तदादाय किल वयं व्यवहारं कुर्मः तस्मात् सत्यपि बाह्ये अर्थे बुद्ध्यारोहम् अन्तरेण प्रमाणादिव्यवहार अनवतारात् तेन किं भवति इत्युक्ते अत्र रत्नप्रभायां न हि बुद्ध्यनारूढस्य नीलादेः प्रमेयत्वव्यवहारः अस्ति प्रमेयत्वं बाह्ये पदार्थे प्रमेयत्वम् अत्र प्रमेयत्वम् अस्ति इति वयं किं बुद्धौ आरोहं विना वक्तुं शक्नुमो वा न अतः बुद्ध्यारूढाकार एव प्रमेयं न बाह्यमित्यर्थः बुद्ध्यारूढः कश्चन आकारः भवति तम् आदाय वयं किमपि वदामः इत्येव एतद्दर्शनेन कश्चन आकारः बुद्धौ स्फुरति तम् आकारम् आदाय वयं व्यवहरामः इत्येव खलु तर्हि तस्मिन् तत्र व्यवहारं प्रति साक्षात् अव्यवहितं कारणं यदस्ति कः बुद्ध्यारोह एव न तु प्रमेयं नापेक्षते ज्ञानम् अस्ति प्रमेये सत्यपि ज्ञानं विना व्यवहारो न भवति प्रमेये सत्यपि ज्ञानं विना व्यवहारो न भवति तर्हि व्यवहारं प्रति साक्षात् कारणीभूतं यत् ज्ञानं तस्मिन्नेव ज्ञाने प्रमेयत्वम् अपि अस्तु ज्ञानमेव प्रमेयम् एवं प्रमेयत्वं प्रमात्वं च अवच्छेदकभेदेन ज्ञाने एव भवतु इति कथञ्चित् कल्पयितुं शक्यते नास्ति बहिर्नास्ति किमपि अस्ति चेदपि तत् ज्ञानस्यैव आकारविशेषः त्रिपुटी इति अतः बुद्ध्यारूढ आकार एव प्रमेयं न बाह्यमित्यर्थः इति रत्नप्रभायाम् एतज्जातं कथं पुनरवगम्यते अन्तस्थ एवायं सर्वव्यवहारः न विज्ञानव्यतिरिक्तः बाह्यः अर्थः अस्ति इति कथम् एवम् अवगम्यते बाह्यः अर्थः नास्ति इति कथम् अवगम्यते इत्युक्ते बुद्ध्यारूढम् आकारम् आदाय एव व्यवहारः इति तु सत्यं सम्यक् तावता बाह्योऽर्थो नास्ति इति किमर्थं बाह्यः अर्थः भवतु इति तत्र समाधानं तदसम्भवात् इत्याह बाह्यस्य अर्थस्य असम्भवात् भवता एव उक्तं खलु बाह्यः अर्थः न सम्भवति इति पूर्वं परमाणुपुञ्जात्मकः वक्तव्यः बाह्यः अर्थः तद् न सम्भवति इति पूर्वम् उक्तं तेनैव न्यायेन योज्यताम् इति न हि बाह्योऽर्थः अभ्युपगम्यमानः परमाणवो वा स्युः तत्समूहः वा स्तम्भादयः स्युः तत्र बाह्यः अर्थः अस्ति इति उच्यते चेत् किं परमाणुरूपाः वा अथवा तत्पुञ्जरूपाः वा स्तम्भादयः केवलं परमाणव एव बाह्यार्थः इति उच्यते वा अथवा इत्युक्ते विज्ञानवादी बौद्धः एनं बाह्यार्थसद्भाववादिनं पृच्छति बाह्यार्थः कः परमाणुर्वा तत् पुञ्जीभूतस्तम्भादयो वा तत्र न तावत् परमाणवः स्तम्भादिप्रत्ययपरिच्छेद्याः भवितुमर्हन्ति परमाण्वाभासज्ञानानुपपत्तेः किं व्याख्यानं पश्यन्तु परमाणवः परमाणव एव इति वक्तव्यं भवता यतः पुञ्जत्वं न सम्भवति इति पूर्वमेव उक्तं तर्हि किं वक्तव्यं परमाणव एव इति अन्ततो गत्वा अङ्गीकर्तव्यं भविष्यति तदपि दुर्निरूपं
तत्र स्तम्भः इति एकत्वप्रत्ययः न स्यात्, प्रत्यये एव न स्यात् सूक्ष्मत्वात्, स्थूलत्वबुद्धिर्न स्यात् स्तम्भादिषु। रत्नप्रभायां व्याख्यानं परमाण्वच्छेदक परमाणवश्चेत् एकस्थूलस्तम्भः इति ज्ञानं न स्यात्, एकः इति न स्यात्, स्थूलः इति न स्यात्, स्तम्भः इत्यपि न स्यात्। किं परमाणुः स्तम्भत्वमस्ति वा? स्तम्भपरमाणुः इति कश्चन परमाणुः अस्ति वा? स्तम्भपरमाणुः, कुम्भपरमाणुः एवं परमाणवः वर्तन्ते वा? परमाणुः चतुर्विधाः एव। तर्हि स्तम्भत्वं कस्मादागतम् इत्युक्ते स्तम्भत्वं नास्ति परमाणौ, एकत्वं नास्ति, प्रत्येकस्य एकसत्त्वेपि एवं। भवता किं वक्तव्यं? पुञ्जे एकत्वमस्ति इति। तत्र प्रष्टव्यं किं पुञ्जो नाम अवयवी खलु, अवयवी अतिरिक्तो नास्ति, दुर्निरूपः, दुर्निरूपता आगता। तथा च एतत् सर्वं दुर्निरूपम् इति अद्वैतिनः वदन्ति खलु, तद्वदेव न तावत् तद्वत् न, परन्तु एकया रीत्या वदति तद्वदेव दुर्निरूपत्वम् उच्यमाने सत्यपि दुर्निरूपत्वम् उक्त्वा तत्र अद्वैतिना सह विवादे सति किं वक्तव्यम्? अद्वैती अपि एवमेव वदति दुर्निरूपत्वं केनापि रूपेण। अवयवः अवयवी अतिरिक्तः अस्ति वा न वा इति पृष्टे कारणातिरिक्तत्वेन कार्यस्य दुर्निरूपत्वात् इति अद्वैतिना उच्यते खलु। इदानीं स्वकीयं मतं विस्मृत्य बौद्धं खण्डयति वा इत्युक्ते तथा न। अद्वैतिना बाह्यार्थस्य दुर्निरूपत्वम् उक्त्वा ज्ञानात्मना सर्वं सत्यम् इति उच्यते वा? क्षणिकविज्ञानात्मना, तदपि क्षणिकविज्ञानात्मना सत्यम् इति उच्यते वा? तन्नोच्यते खलु। अयं तथा वदति, बाह्यार्थविषये सर्वं कोलाहलम् अङ्गीकृत्य सम्यगेव दुर्निरूपत्वम् आमोद्य अनन्तरं विज्ञानविषये आगतं, विज्ञानं तु सत्यमेव इति। अत एव शून्यवादी एनमपि खण्डयति। शून्यवादी आगत्य किं कृतवान्? भोः बाह्यार्थसद्भाववादे बाह्यार्थदूषणकाले या दुर्निरूपता भवता उक्ता सा दुर्निरूपता विज्ञानविषयेपि तुल्या। तस्मात् तदपि दुर्निरूपं, तदपि नास्ति इति अन्ते शून्यवादी आगत्य स्थितवान्। एवमेव शून्यवादः आनीतः। क्रमेण दुर्निरूपताम् आलोच्यैव तस्मात् किं भवति? कारणात्मना सत्यत्वम् उच्यते वा? अत्यन्त ऐक्यम् उच्यते वा? एतत् सर्वं बौद्धमते भिन्नं विलक्षणं। तेन तु अत्यन्त ऐक्यम् उच्यते बाह्यार्थस्य। कारणात्मना सत्यत्वं किमर्थं वक्तव्यं तथा? कारणात्मना सत्यत्वम् इति कोऽर्थः? कारणं सत्यम् इत्येव अर्थः। कारणात्मना सत्यत्वम् इति अस्माकं भाषा कुत्रचित् स्यात् चेदपि कारणं सत्यम् इत्येव अर्थः। कार्यविशिष्टरूपेण सत्यम् इति नोच्यते खलु। अयं तु विज्ञानवादी विषयस्य बाह्यस्य विषयस्य ज्ञानेन सह अत्यन्त ऐक्यं वदति। ज्ञाने घटत्वमस्ति इति वदति। ज्ञाने घटत्वमस्ति इति अस्माभिर्नोक्तं, केनापि नोक्तं। अत्र किं दृष्टिसृष्टिवादेपि नोक्तं। दृष्टिसृष्टिवादेपि ज्ञानमेव घटः इति नोक्तं। घटस्तु बहिरेव अध्यस्थः बाह्यपदार्थः। घटस्य सृष्टिः दृष्टिरेव इत्युक्तं खलु। सृष्टिः बहिः अन्यपदार्थो न। दृष्टेः उत्पत्तिरेव सृष्टिः इत्युक्तं। सृष्टिः दृष्टिः इत्युक्तं। सृज्यं दृष्टिः इत्युक्तं वा? नोक्तं। सृज्यं तु बहिः प्रतीयते चेत् बहिरेव कल्पनीयं। तस्य उचिता सत्तापि दातव्या, कापि सत्ता दातव्या अन्ततो गत्वा। व्यावहारिकसत्ता इति प्रातिभासिकसत्ता इति विभागो नास्ति दृष्टिसृष्टिवादे। तथापि व्यवहारापेक्षिता काचित् सत्ता अङ्गीकृता खलु। बहिरेव अध्यासः स्वीकृतः। बाह्यं यत् प्रतीयते तत् बाह्यत्वेनैव अध्यसनीयं। यथा प्रतीति अध्यासं स्वीकृत्य व्यवस्था कृता। तस्मात् दृष्टिसृष्टिवादोपि न बौद्धमतम्। अपि च नित्यं ब्रह्मस्वरूपं पृथक् अङ्गीकृतं च तत् सर्वथा तत्कृतं वैलक्षण्यं तु अस्त्येव। ब्रह्मस्वरूपम् इति स्थिरं किञ्चित् वस्तु आदाय खलु
अस्माभिः सर्वापि क्रीडा क्रियते तद्विना केवलं विज्ञानं क्षणिकम् इति उक्त्वा तत्रैव सर्वं तदभिन्नम् इत्युक्त्वा तदभिन्नत्वमपि अत्र किम् एते कथं खण्डयन्ति विज्ञानवादिनः इत्युक्ते अथवा शून्यवादिनः यदा विज्ञानवादिनं खण्डयन्ति अथवा विज्ञानवादिनः बाह्यार्थसद्भाववादिनं खण्डयन्ति तदानीं किं शून्यवादिनः एवं वक्तव्यं शून्यवादिनः विज्ञानवादिनां खण्डनं यदा कुर्वन्ति तदानीम् अत्यन्ताभिन्नत्वं कथम् इति पृष्ट्वैव खण्डयन्ति अत्यन्त अभिन्नत्वं बाह्यार्थस्य घटस्य बाह्यत्वेन प्रतीयमानस्य विज्ञानाकारमात्रत्वम् इत्युक्ते कोऽर्थः विज्ञानेन अत्यन्ताभिन्नत्वम् इति अत्यन्ताभिन्नत्वं कथं कल्पयितुं शक्यते अस्तु तर्हि भिन्नाभिन्नत्वं भिन्नाभिन्नत्वं न वक्तव्यं विरोधात् इति खण्डयन्ति भिन्नाभिन्नत्वम् इति भेदाभेदसम्बन्धः तादात्म्यम् इत्युच्यते खलु तद् न शक्यते अत्र भगवत्पादैरपि खण्डनकाले भेदाभेदः अस्तु तर्हि न विरोधात् इत्युक्तं भेदाभेदयोः विरुद्धत्वात् न स्वीकर्तुं शक्यते तर्हि भवतापि तदेव स्वीक्रियते खलु अद्वैतमते कार्यकारणभावस्थले कार्यकारणयोर्भेदाभेदः खलु स्वीकृतः तदेव तर्हि तदत्र खण्ड्यते बौद्धैः सह भाषणकाले भेदाभेदः परस्परविरुद्धः कथम् एवं स्वीक्रियते इत्युक्ते द्वयोर्मध्ये एकस्य काल्पनिकत्वं स्वीकृत्य विरोधं परिहृत्य स्वीक्रियते अस्माभिः भेदाभेदयोर्मध्ये उपादानोपादेयभावस्थले भेदः काल्पनिकः अभेदः वास्तविकः इति स्वीकृत्य युज्यते यत्र कुत्रापि भेदाभेदः इति यदा उच्यते केनचित् रूपेण भेदः तत्र काल्पनिकः इति स्वीकृत्य भेदाभेदयोर्विद्यमानं विरोधं परिहृत्य तत् स्वीक्रियते तस्मात् अस्माकं तत्र क्लेशो नास्ति ये तु भेदाभेदयोः समसत्ताकत्वं स्वीकृत्य व्यवहरन्ति तेषामेव क्लेशः मीमांसकाः तथा व्यवहरन्ति तेषां तु सत्ताभेदः इति नास्ति अस्माभिस्तु सत्ताभेदं स्वीकृत्य सर्वत्र व्यवस्था क्रियते बहिः पदार्थो नास्ति इति अस्माभिः अनुमानं क्रियते वा अनुमानं क्रियते बहिः इति नोच्यते बहिः इत्युच्यते विज्ञानात् बहिः नास्ति तथा नोच्यते विज्ञानात् बहिः इति नोच्यते दृश्यं नास्ति इति उच्यते दृश्यं नास्ति इति विज्ञानात् बहिः इत्येव अर्थः आयाति वा दृश्यम् इत्युक्ते तत् भवति परन्तु को विशेषः इत्युक्ते तत्र दृक्पदार्थः स्थिरत्वेन स्वीकृतः आत्मा दृश्यम् इत्युक्ते ततो बहिः तद्भवति परन्तु क्षणिकं किञ्चित् वृत्तिरूपं ज्ञानमादाय ततो बहिः इत्युच्यते वा क्षणिकं किञ्चित् वृत्तिरूपं ज्ञानमादाय वृत्तिरूपात् ज्ञानात् अपेक्षया बहिः घटो नास्ति किन्तु वृत्तिरेव घटः इत्युच्यते वा स्वप्नदशायामपि नोच्यते स्वप्नज्ञानमपि प्रक्रियां पश्यतु स्वप्नज्ञानं अस्ति कश्चित् पक्षः सोपि न मुख्यपक्षः मायापरिणामः अविद्यापरिणामः इत्येव अन्तःकरणस्यैव परिणामः घटः इत्युच्यमानेपि अन्तःकरणस्यैव परिणामः घटः इत्युच्यमानेपि तस्मिन् पक्षे ज्ञानम् अन्तःकरणपरिणामो न स्वप्ने स्वाप्निकरथगजाद्याकारेण यः परिणामः सः अन्तःकरणस्यैव परिणामः इत्युच्यमानेपि इदानीम् अन्तःकरणम् एव घटः इत्यस्तु स्वप्ने दृश्यमानघटः परन्तु इदानीं स्वाप्निकघटज्ञानं नाम अन्तःकरणवृत्तिर्न इदानीम् आम् तस्मिन् पक्षे घटः अन्तःकरणवृत्तिश्चेत् ज्ञानं न अन्तःकरणवृत्तिः तथा वक्तव्यम् अस्ति भोः अन्तःकरणं विषयाकारेण परिणमते इत्यस्य कोऽर्थः नास्ति नास्ति अस्ति चेदपि सा वृत्तिरन्या कल्पनीया अवगतं खलु बौद्धमतात् वैलक्षण्यं जातं तथा स्वीकारेपि क्लेशो नास्ति नापेक्ष्यते परन्तु तथा भवतां मतं कृत्वा चिन्तया उच्यते चेदपि विषयः अन्यः ज्ञानमन्यत् विषयः अन्यः ज्ञानमन्यत् सर्वत्र अपेक्षते तस्मात् ज्ञाने विषयत्वं कल्पितम् इति तु नास्ति सर्वथा नास्ति कस्मिन्नपि पक्षे नास्ति
वृत्तौ एव घटत्वमस्ति इति कुत्रचित् अद्वैतसिद्धान्ते श्रुतं वा नास्ति। अतः एतेषां वैलक्षण्यं तथा वर्तते। तथा च एतत् सर्वं विवेकः नास्ति बहूनां महाजनानाम् इति कृत्वा सर्वं दृष्ट्वा एकरूपमिति प्रतीयते। स्वप्नप्रक्रियां न जानन्ति जनाः, तथा न जानन्ति, सम्यक् न जानन्ति। अतः आपाततः किञ्चित् स्वीकृत्य बौद्धमतमेव अत्र उच्यते इति वदन्ति। पण्डितानां मध्येपि बहूनां भ्रमो जातः खलु। माध्वाः तैव खण्डयन्ति, बौद्धतत्त्वमेव प्रकारान्तरेण उपन्यस्तम् इति रामानुजेन बौद्धेन च माध्वेन च खण्डनं क्रियते। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन् इति बौद्धमतमेव इति। निज अन्तर्गतमेव विश्वं बहिः पश्यन् इति। अस्य तथा अर्थो न वक्तव्यः। यथा निद्रया स्वप्ने यथा अन्तर्गतमेव विश्वं बहिरिव पश्यति, वस्तुगत्या बहिर्नास्ति, अन्तरेव वर्तते इति अर्थो वा? न, तस्य अन्तः बहिः इत्यस्य तथा यथाश्रुतार्थो नास्ति। अस्तु, तथापि एवं बहुविधं वैलक्षण्यं बौद्धमतापेक्षया अस्ति चेदपि तत्र किं तेषां या निरूपणप्रक्रिया वर्तते खलु, विषयाणां दुर्निरूपत्वोपपादनाय बौद्धानां मध्ये यः कलहः किमस्ति, बाह्यार्थसद्भाववादिनां खण्डनाय विज्ञानवादिभिः आश्रिता या प्रक्रिया, एवं विज्ञानवादिनां खण्डनाय शून्यवादिभिः आश्रिता या प्रक्रिया, सा सर्वापि प्रक्रिया अस्माभिः अनुमोद्यते। सा प्रक्रिया अनुमोद्यते। किमर्थम् अनुमोद्यते इत्युक्ते दुर्निरूपत्वं लभ्यते इति। परन्तु एकस्य दुर्निरूपत्वम् आलोच्य, बाह्यार्थस्य दुर्निरूपत्वम् आलोच्य क्षणिकविज्ञानस्य सुनिरूपत्वं यद्व्यवस्थाप्यते तत्र सः पतति। तत्र कथं बुद्धिः क्षीणा? बाह्यार्थस्य दुर्निरूपत्वव्यवस्थापनकाले यत् बुद्धितैक्षिण्यमासीत् तत् विज्ञानस्य निरूपणकाले कथं गतम्? इदमेव शून्यवादी पृच्छति। तर्हि शून्यं सर्वं शून्यम् इति व्यवस्थापयतः कथं लोकव्यवहारः? एवञ्च एतत् सर्वम् एकया रीत्या अस्माकं विचाराय उपयुज्यते तद् वदामि। परमार्थतत्त्वव्युत्पादनकाले इयमपि चिन्ता अपेक्ष्यते। एतेषाम् अत्र बौद्धाः ते किमपि वदन्तु इति न, तेषामपि चिन्तनप्रक्रिया अस्माकं बहुत्र अपेक्ष्यते। तत् सिद्धान्तः सः इति न। द्वयोर्मध्ये सत्ताभेदस्वीकारे अस्माभिरपि पश्यतु, मिथ्यात्वानुमाने प्रतिपन्नोपाधौ त्रैकालिकनिषेधः इत्युक्त्वा किमपि नास्ति, ब्रह्मातिरिक्तं नास्ति इत्येव अनुमानप्रयोगः कदाचित् क्रियते। दृक्स्वरूपं यदस्ति ब्रह्म तद्भिन्नं किमपि दृश्यं नास्ति इत्येव अनुमानं क्रियते। परन्तु इदमपि अनुमानं बाह्यार्थ अविरोधेन प्रत्यक्षादिप्रमाणस्य अपेक्षितं सोचितं विषयं समर्प्यैव पर्यवस्यति पक्षे साध्यं नास्ति वा? व्यवहारयोग्यानां व्यावहारिकसत्तां तत्काले प्रतिभासयोग्यानां प्रातिभासिकसत्तां च दत्वा एव इदं साध्यं पक्षे पर्यवस्यति, न तु एवमेव। तदवगन्तव्यं। साध्यनिर्देशकाले तत्र अव्युत्पन्नानां भयं भवति, किमुच्यते तैः इति। नास्ति इत्युक्ते कोऽर्थः? नास्ति इति साध्यनिर्देशस्य तत्र साध्यनिर्देशस्तथा क्रियते। अनुमानप्रक्रियां न जानन्ति जनाः, कथं पक्षे साध्यं पर्यवस्यति। एवमेव निर्देशमात्रं दृष्ट्वा सर्वं जातमिति न। अतः तत्र अस्माकं व्यवहारं दृष्ट्वा कदाचित् बौद्धव्यवहार इव भाति तथा, परन्तु अन्तर्गतं तथा न। अभिप्रायस्तु सः न। अस्तु, इदं सर्वम् इदानीम् अवश्यं पीठिकारूपेण ज्ञातव्यमेव। इदं सर्वं मनसि निधाय अस्माकं मते किं वैलक्षण्यम् इति सम्यक् मनसि निधाय इदं पठनीयं, तावदेव। कोऽपि क्लेशः नास्ति। तत्र न तावत् परमाणवः स्तम्भादिप्रत्ययपरिच्छेद्याः भवितुमर्हन्ति। परमाण्वाभासज्ञानानुपपत्तेः
नापि तत्समूहाः स्तम्भादयः तेषां परमाणुभ्यः अन्यत्व अनन्यत्वाभ्यां निरूपयितुमशक्यत्वात् बाह्यार्थं निराकरोति विज्ञानवादी इदानीं विज्ञानवादी बाह्यार्थं निराकरोति अत्र प्रकृतम् आगच्छतु एवं जात्यादीनपि प्रत्याचक्षीत जात्यादीन् बाह्यान् पदार्थान् व्यक्तेः निराकरणे जातिरपि निराकृता इति अनुगतप्रत्यादिकं भ्रमः इति खलु अनुगतप्रतीत्यन्यथानुपत्या जातिः कल्पनीया अनुगतप्रत्ययेव भ्रमः इति स्थिते जातिकल्पनं नापेक्षते इत्येवं रीत्या जात्यादयोपि अन्ये पदार्थाः प्रत्याख्येयाः भवन्ति अपि च अनुभवमात्रेण साधारणात्मनः ज्ञानस्य जायमानस्य योऽयं प्रतिविषयं पक्षपातः स्तम्भज्ञानं गुड्यज्ञानं घटज्ञानं पटज्ञानमिति नासौ ज्ञानगतविशेषमन्तरेण उपपद्यते इत्यवश्यं विषयसारूप्यं ज्ञानस्य अङ्गीकर्तव्यं पश्यन्तु ज्ञानस्य विषयसारूप्यम् अङ्गीकर्तव्यं ज्ञानस्य विषयसारूप्यम् अङ्गीकर्तव्यं कुतः ज्ञाने विद्यमानं विशेषमादाय खलु वयं व्यवहरामः यदि ज्ञानस्य विषयसारूप्यं न स्यात् तर्हि विषयाकारेण ज्ञानं न प्रतीयेत तर्हि विषयविषयकव्यवहारं न कुर्मः न कुर्याम तस्मात् किं कर्तव्यम् अवश्यं ज्ञाने विषयसारूप्यं स्वीकर्तव्यं किं लिखितम् अपि च अनुभवमात्रेण पश्यतु अनुभवमात्रेण साधारणात्मनो ज्ञानस्य पङ्क्तियोजनं कर्तव्यम् अनुभवमात्रेण साधारणात्मनो ज्ञानस्य इत्युक्ते ज्ञानत्वेन रूपेण इत्यर्थः अनुभवत्वेन ज्ञानत्वेन रूपेण ज्ञानम् एकरूपं ज्ञानम् इत्येव स्यात् तर्हि ज्ञानत्वेन रूपेण ज्ञाने को विशेषः अत एव वयं ज्ञानस्य आकारं वद इत्युक्ते अयं घटः इति विषयस्य आकारः खलु उच्यते यत् प्रतीयते तदेव खलु उच्यते कुतः ज्ञानस्य आकारः नास्ति स्वयम् इति स्थिते अनुभवमात्रेण साधारणात्मनो ज्ञानस्य सर्वेषां ज्ञानानां ज्ञानत्वेन रूपेण साधारणत्वे स्थिते अपि जायमानस्य योऽयं प्रतिविषयं पक्षपातः जायमानस्य ज्ञानस्य प्रतिविषयं पक्षपातो दृश्यते प्रतिविषयं पक्षपातो वा विषयविषयता दृश्यते प्रतिविषयम् उत्पद्यमानस्य ज्ञानस्य तत्तद्विषयकता तत्तद्विषयता निरूपकत्वं दृश्यते खलु कोऽर्थः तत् किं तत् इति विचारणीयं नैयायिकेन किं वक्तव्यं विषयस्तु बहिरस्ति तद्विषयता विषयता वर्तते तन्निरूपकत्वं ज्ञाने अस्ति तावद्दूरं किमर्थं ज्ञानस्यैव आकारः इत्युच्यताम् इति विषयस्तु बहिः किमर्थं कल्पनीयः गौरवम् अतः परन्तु ज्ञानत्वेन रूपेण एकरूपस्यापि ज्ञानस्य प्रतिविषयं पक्षपातः अस्ति वैलक्षण्यं प्रतिविषयं वैलक्षण्यं प्रतीयते तत्तद्विषयविषयकता तत्तद्विषयविषयकत्वेन ज्ञानं प्रतीयते कथं कुड्यज्ञानं घटज्ञानं पटज्ञानम् इति एवं प्रतीयते नासौ ज्ञानगतविशेषमन्तरेण उपपद्यते अवश्यं ज्ञाने कश्चन विशेषस्तु अवश्यं स्वीकर्तव्यः भवता ज्ञानं वस्तुगत्या एकरूपम् इति न वक्तव्यं ज्ञाने एव कश्चन विशेषः स्वीकर्तव्यः तर्हि भवता कः यत्नः क्रियते विषये विद्यमानं विशेषम् आदाय ज्ञाने विषयः कल्प्यते मया तु लाघववादिना किं क्रियते विषयमेव निराकृत्य ज्ञानस्यैव अयं विशेषः इति कल्प्यते विषयसारूप्यं ज्ञानस्य अङ्गीकर्तव्यं तदेव अग्रे उच्यते अङ्गीकृते च तस्मिन् विषयाकारस्य ज्ञानेनैव अवरुद्धत्वात् अपार्थिका बाह्यार्थसद्भावकल्पना अङ्गीकृते च तस्मिन् विषयाकारस्य ज्ञानेनैव अवरुद्धत्वात् कोऽर्थः प्राचीनशैल्या लिख्यते विषयाकारस्य ज्ञानेन अवरुद्धत्वात् इत्युक्ते ज्ञानस्यैव स्वयं विषयाकारत्वकल्पने बाह्यस्य विषयस्य अकल्पनीयत्वात् अवरोधो नाम कल्पनाप्रतिबन्धः बाह्यविषयकल्पनमेव मास्तु ज्ञानेनैव इयं विषयाकारता निर्वोढुं शक्यते इति ज्ञानस्वरूपमेव आदाय अस्य विषयाकारता प्रतीयमाना या विषयाकारता सा निर्वोढव्या अस्य अर्थः कः ज्ञाने एव घटत्वं कल्प्यताम् घटो नाम बहिः किञ्चिदस्ति घटत्वविशिष्टः तदाकारकं किञ्चित् ज्ञानम् उत्पद्यते इति कल्पनापेक्षया ज्ञानमेव घटाकारम् इति कल्प्यताम् तस्मात्
सर्वं ज्ञातैकसत्ताकम् इति न अयुक्तम् ज्ञातैकसत्ताकं नाम समकालीना एव सत्ता विषयसत्ता इति विषयः बहिः स्वीकृतः भवता न सा भाषा न वक्तव्या ज्ञानात् बहिर्विषयं स्वीकृत्य एव ज्ञातैकसत्ताकत्वं वक्तव्यम् एवं च तां ज्ञातैकसत्ताकत्वेन प्रतीयते विषयः सर्वोपि विषयः प्रथमतः ज्ञातैकसत्ताकः प्रतीयते इति वक्तव्यं ज्ञानभिन्नकाले तस्य सत्ता वर्तते इत्यत्र मानं नास्ति इति वक्तव्यं ज्ञानभिन्नकाले सः विषयः तत्र अस्ति इत्यत्र किमपि मानं नास्ति इति प्रथमतः उक्त्वा ज्ञातैकसत्ताकत्वं समर्थ्य तर्हि ज्ञातैकसत्ता अन्या विषये किमर्थं कल्पनीया ज्ञानमेव अस्तु विषयः इति वक्तव्यम् एवञ्च ज्ञातैकसत्ताकत्वमेव ज्ञानाकारत्वम् इति न ज्ञातैकसत्ताकत्वम् आदाय भवता ज्ञानाकारत्वं कल्प्यतां लाघवेन तथा अस्तु ज्ञातैकसत्ताकत्वकल्पनं नाम किं भवति ज्ञानमिति किञ्चिदस्ति विषयोपि ज्ञानविषयीभूतो या विषयः सः ज्ञातः ज्ञानयोग्यः कश्चन विषयोप्यस्ति तस्य काचन सत्ताप्यस्ति सा ज्ञानसमकाला इदमेव ज्ञातैकसत्ताकत्वं तदादाय सः शिक्षणीयः ज्ञातैकसत्ताकत्ववादी शिक्षणीयः किमर्थं यत्नः ज्ञानमेव अस्तु इति लाघवेन तदेव अङ्गीकृते च तस्मिन् विषयाकारस्य ज्ञानेनैव अवरुद्धत्वात् तस्मिन् ज्ञाने विषयाकारत्वम् अङ्गीकर्तव्यं वा न वा विषय अनाकारं ज्ञानमादाय त्वया विषयव्यवहारः कर्तुं न शक्यते तर्हि अवश्यं ज्ञाने विषयाकारता स्वीकर्तव्या इति आगतं तर्हि ज्ञानेनैव अवरुद्धम् इदं ज्ञानेनैव अवरुद्धं नाम ज्ञानस्यैव स्वयं स्वनिष्ठविषयाकारत्वे स्वीक्रियमाणे बहिर्विषयस्य कल्पना अवरुद्धा प्रतिबद्धा इत्यर्थः नापेक्षते अपार्थिका बाह्यार्थसद्भावकल्पना बाह्यार्थो वर्तते यदि इयं कल्पना एव व्यर्था अपार्था व्यर्था अपार्था नाम व्यर्था सांख्यकारिकायाम् आरम्भे आगच्छति अपार्था इति अपि च सहोपलम्भनियमात् अभेदो विषयविज्ञानयोरापतति अपि च सहोपलम्भनियमात् युक्त्यन्तरं वदति सहोपलम्भनियमः अस्ति इति कृत्वा सहोपलम्भनियमात् अभेदो विषयज्ञानयोः सहोपलम्भनियमः इत्युक्ते विषयं विना ज्ञानं नोपलभ्यते ज्ञानं विना विषयो नोपलभ्यते विषयः उपलभ्यते इत्यस्यैव ज्ञानमस्ति इत्यर्थः एवं खलु ज्ञानं विना विषयः उपलभ्यते वा उपलभ्यते इत्यस्य कोऽर्थः तर्हि विषयीक्रियते इत्यर्थः ज्ञानं विना विषयो न विषयीक्रियते विषयं विना ज्ञानं न निरूप्यते ज्ञानं न प्रतीयते एवं सत्यम् अस्तु ज्ञानं न प्रकाशते ज्ञानविषयकज्ञानान्तरम् इत्यादिकम् इदानीं प्रक्रिया लोकरीत्या कथं वक्तव्यं विषयं विना ज्ञानं न प्रकाशते ज्ञानं विना विषयो नोपलभ्यते ज्ञानं विना विषयो नोपलभ्यते इत्युक्ते ज्ञानं विना विषयो न विषयीक्रियते इच्छादिना विषयीक्रियते खलु इति न प्रष्टव्यं ज्ञानं विना इच्छया विषयीक्रियते वा ज्ञानं विना इच्छया विषयीक्रियते वा किमपि न तर्हि इच्छायाः अतिरिक्तं विषयत्वमेव नास्ति इच्छायाम् अन्या विषयता न स्वीक्रियते इति ज्ञानविषयता एव इच्छायाम् एवम् उपाधिना प्रतीयते औपाधिकी प्रतीयते इत्यस्ति इदं निरूपणं वेदान्तेऽप्यस्ति इच्छायाः स्वातन्त्र्येण सविषयकत्वं न स्वीकर्तव्यम् इति ज्ञानस्य सविषयकत्वम् आदाय एव इच्छायाः तज्जन्यत्वमहिम्ना इच्छायाः अपि सविषयकत्वव्यवहारः इति सिद्धौ वर्तते कृतेरपि तथैव इति अस्ति एवञ्च सहोपलम्भनियमात् अभेदो विषयज्ञानयोरापतति ज्ञेयं ज्ञानाभिन्नं
अत्र अनुमानं प्रदर्शितं रत्नप्रभायां ज्ञेयं ज्ञानाभिन्नं ज्ञानोपलम्भक्षणनियतोपलम्भग्राह्यत्वात् ज्ञानोपलम्भक्षणनियतोपलम्भविषयत्वात् ज्ञानोपलम्भक्षणे नियतः यः उपलम्भः विषयोपलम्भः तद्विषयत्वात् इदमपि किं भवति ज्ञानोपलम्भं विषयोपलम्भं च पृथक् स्वीकृत्य हेतुनिर्देशः परं प्रति ज्ञानोपलम्भः ज्ञानोपलम्भकालीनः यः उपलम्भः विषयोपलम्भः तद्विषयत्वमेव विषयस्य अस्ति तर्हि विषयः बहिर्मास्तु इति न च एतत् तर्हि किं जातम् अत्र अनेन किं जातम् इत्युक्ते ऐक्यं ययोः नियमेन सहोपलम्भः तयोरैक्यम् इति लाघवेन कल्प्यते न चैतत् स्वाभाविके न चैतत् स्वभावविवेके युक्तं प्रतिबन्धकारणाभावात् तस्मादप्यर्थाभावः इति पश्यन्तु अत्र तर्कः वक्तव्यः खलु अनुमानेन अयं किं साधयति ज्ञेयं ज्ञानाभिन्नम् इति साधयति ज्ञेयं ज्ञानाभिन्नं सहोपलम्भात् इति सहोपलम्भः इत्यस्य परिष्कारः उक्तः तर्हि सहोपलम्भमात्रेण ज्ञानज्ञेयोः अभिन्नत्वं साधयति तत् किमर्थं सा हेतुरस्तु साध्यं मास्तु इति पृष्टे तथा न एतत् ऐक्ये सत्येव सम्भवति यदि ऐक्यं न स्यात् ज्ञेयस्य ज्ञानाभिन्नत्वं न स्यात् तर्हि ज्ञानेन सहोपलम्भनियमो न स्यात् इति न चैतत् कुतः उच्यते प्रतिबन्धकारणाभावात् न चैतत् स्वभावविवेके युक्तं प्रतिबन्धकारणाभावात् अर्थः अवगतो वा प्रतिबन्धो नाम सम्बन्धः इत्यर्थः एतत् नाम अयं स्वभावः सहोपलम्भनियमः यः अनुभूयते सः स्वभावविवेके सति न युक्तं स्वभावविवेको नाम स्वाभाविकभेदः इत्यर्थः विवेको नाम भेदः ज्ञानज्ञेयोः भेदस्वीकारे एतन् नैव निरूपयितुं शक्यते भेदस्वीकारे किं भवति सम्बन्धो वक्तव्यः ज्ञानज्ञेयोः कः सम्बन्धः इति वक्तव्यम् एतद् दुर्निरूपमिति कथं भवता ज्ञातव्यम् अद्वैतिनः पृच्छन्तां ते व्युत्पादयिष्यन्ति ज्ञानज्ञेयोः सम्बन्धः दुर्निरूपः इति आम् विषयविषयीभावो नाम कोऽयं विषयविषयीभावः इति पराक्रमः अद्वैतग्रन्थे एव वर्तते तत्सर्वं बौद्धानामपि इष्टम् एतादृशविषयः बौद्धग्रन्थे प्रागेव अस्ति अत एव तस्मिन् विषये अद्वैतिनां बौद्धानां सकाशात् शिक्षणं प्राप्तमस्ति कथं तद्दुर्निरूपत्वं निरूपणीयमिति ज्ञानविषययोः सम्बन्धस्य दुर्निरूपत्वं कथं पर्यालोचनीयम् इति बौद्धाचार्याणां सकाशात् शिक्षा प्राप्ता वर्तते परन्तु तस्य पर्यवसानं कुत्र कर्तव्यम् इत्यत्र ते न अस्माकं सम्मताः अतः अद्वैतिनः पृच्छन्तामिति न अद्वैतिभिरपि तत्र दुर्निरूपता व्यवस्थापनं बौद्धकुलात् शिक्षितमस्ति शिक्षा प्राप्ता वर्तते नाम अद्वैतसम्प्रदाये तन्नास्ति इति न एवं न वक्तव्यं बौद्धग्रन्थं दृष्ट्वा एव इदम् अवगतम् इति न मया कौतुकार्थम् उक्तं तावदेव नाम बौद्धग्रन्थे तस्य विशिष्य व्युत्पादनम् अस्ति तदर्थं मया उच्यते नाम किं भवति साम्प्रदायिकरीत्या एवं न वक्तव्यं साम्प्रदायिकरीत्या बौद्धग्रन्थं दृष्ट्वा एव दुर्निरूपता अस्माभिरवगता इति न वक्तव्यं परन्तु किमस्ति अस्माकं ग्रन्थेषु तत्र निरूपणप्रकारः यदा आगतः ततः प्रागेव बौद्धानां ग्रन्थेषु सः प्रकारो वर्णितः ततः मया तदादाय उक्तं लौकिकभाषया उक्तम् एते न जानन्ति इति न परन्तु तत् तैः लिखितं तत्र ग्रन्थे लिखितं कथं निरूपणं कर्तव्यमिति ज्ञानविषयो सम्बन्धो दुर्निरूपः इति तत्र कस्मिंश्चित् अंशे अस्माकं सर्वाणि भारतीयदर्शनान्येव खलु तत्र तथा अस्पृश्यता नास्ति तेषां युक्तः अंशः तत्र स्वीक्रियते तत्र कः क्लेशः कः दोषः तत्र न चैतत् स्वभावविवेके युक्तं प्रतिबन्धकारणाभावात् तस्मादप्यर्थाभावः स्वप्नादिवच्च इदं द्रष्टव्यं बुद्धिपारोहार्थं कश्चन दृष्टान्तोपि उच्यते केवलम् अनुमानं प्रदर्शितं कः दृष्टान्तः स्वप्नवत् स्वप्ने तथा अस्ति इति यथा हि
स्वप्नमायामरीच्युदकगन्धर्वनगरादिप्रत्ययाः विनैव बाह्येनार्थेन ग्राह्यग्राहकाकारा भवन्ति स्वप्ने यत्किमपि दृश्यते बाह्यः अर्थो न वर्तते तथापि ज्ञानमेव तदाकारं प्रतीयते इति वक्तव्यं ग्राह्यग्राहकाकाराः भवन्ति ग्राह्याकारेण ग्राहकाकारेण च ज्ञानाकारेण विषयाकारेण च सहोपलम्भः सर्वं स्वप्ने यथा पश्यन्तु इदं स्वप्नदृष्टान्तं स्वीकृत्य निरूपयन्ति एवं जागरितगोचराः अपि स्तम्भादिप्रत्ययाः भवितुमर्हन्ति इत्यवगम्यते एवमेव जागरितगोचराः अपि स्तम्भादिप्रत्ययाः स्वप्नदृष्टं न्यायेनैव यदि उपपादयितुं शक्यन्ते तर्हि बाह्यार्थकल्पने महद्गौरवं यावन्ति ज्ञानानि तावन्तो विषयाः कल्पनीयाः खलु भवता यावन्ति ज्ञानानि तावन्तो विषयाः कल्पनीयाः मया तु यावन्ति ज्ञानानि तावन्त्येव पदार्थाः विषयान् बहिर्न कल्प्यन्ते इति मम महल्लाघवं वर्तते इति लाघवयुक्तिरेव एवं जागरितगोचराः अपि स्तम्भादिप्रत्ययाः भवितुमर्हन्ति इत्यवगम्यते प्रत्ययत्वाविशेषात् स्वप्नप्रत्ययोपि प्रत्ययः अयमपि प्रत्ययः इति प्रत्ययत्वादिति हेतुः कर्तव्यः प्रत्ययत्वाविशेषात् कथं पुनः असति बाह्यार्थे प्रत्ययवैचित्र्यम् उपपद्यते तर्हि बाह्यः अर्थो नास्ति चेत् प्रत्ययवैचित्र्यं कथं तदुच्यतां प्रश्नः भवति अस्माकं पक्षतः अस्माकं तु किं भवति इत्युक्ते ज्ञानस्य आकारः प्रदर्श्यताम् इत्युक्ते विषयाकारः खलु त्वया प्रदर्श्यते इत्युक्ते सत्यं ज्ञानस्य स्वतः आकारो नास्ति अर्थेनैव विशेषो हि निराकारतया धियाम् इति ज्ञानस्य स्वगतः कश्चन आकारो नास्ति अत एव मया विषयाकारः प्रदर्श्यते परन्तु विषयस्य तु स्वगतः आकारो वर्तते इति कृत्वा अर्थेनैव विशेषो हि निराकारतया धियाम् इति इयम् उदयनाचार्यकारिका आत्मतत्त्वविवेके अद्वैतं वदति इति न न्यायशास्त्रमेव वदति उदयनाचार्यः परन्तु न्यायशास्त्रानुसारेणापि ज्ञाने स्वगतविशेषो नास्ति इत्युक्ते कोऽर्थः बौद्धमतं वत् विशेषो नास्ति इति ज्ञानस्यैव आकारविशेषः विषयो नाम इति नाङ्गीकर्तव्यं कुतः ज्ञाने स्वगतस्य विशेषस्य अभावात् तर्हि कथं ज्ञाने वैचित्र्यम् अनुभूयते अर्थेनैव विशेषो हि अर्थेन इति अभेदतृतीया अर्थ एव विशेषः इत्यर्थः ज्ञाने विशेषो नाम अर्थ एव घटविषयकत्वमेव ज्ञाने विशेषः घट एव विशेषः विषयतासम्बन्धेन घट एव ज्ञानस्य विशेषः घटज्ञानस्य पटज्ञानापेक्षया को विशेषः इत्युक्ते विषयतासम्बन्धेन घट एव विशेषः इत्यर्थः उदयनाचार्यवाक्यस्य तर्हि विषये तु स्वयम् आकारो वर्तते तर्हि आकारवता विषयेण सह सन्निकर्षं प्राप्य उत्पद्यमानं ज्ञानं घटाकारं घटेन सह सन्निकर्षं प्राप्य उत्पद्यमानं ज्ञानं घटाकारं पटेन सह चेत् पटाकारम् इति अस्माकं व्यवस्था वर्तते तव तु बहिरर्थ एव नास्ति तर्हि सन्निकर्षस्यापि उपयोगो नास्ति तर्हि ज्ञानं कथम् एवं वैचित्र्येण भासते इत्युक्ते अविद्या वासना इत्यादि शब्दाः तत्र प्रयोक्तव्याः अस्माभिः वृत्तिः विषयाकारेण परिणमते इत्यस्य अर्थः कः वर्णितः मृदः घटाकारता इति उच्यते वा विषयविषयको भवति इत्येव खलु अर्थः मृदः घटाकारता अन्तःकरणस्य घटाकारता इत्यस्य एक एव अर्थो नास्ति मृदः घटाकारता इत्युक्ते मृदः एव मृदेव घटः अत्र अन्तःकरणमेव घटः इति न घटस्तु बहिरस्ति नास्ति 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 तदेव अत्र एवम् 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 अत्रापि घटस्य उपादानं ज्ञानम् इति बौद्धेन नोच्यते घटविषयकज्ञानम् इति त्वया यदुच्यते तत् ज्ञानमेव घटः इति तावदेव तत्र परिणमते इत्यादि शब्दोपि न वक्तव्यः तस्मिन् क्षणिकविज्ञाने घटत्वमस्ति समाप्तं तावदेव मतान्तरसाङ्कर्येण न वक्तव्यम् अस्माभिः शास्त्रप्रतिपादनकाले जागरूकतया वक्तव्यम् तर्हि तत्र किं भवति अनादिवासनावशादिति तदेव अनादिवासनावशात् इत्यस्य अयमर्थः पूर्वपूर्वविज्ञाने यः आकारः सः उत्तरविज्ञाने प्रतीयते पूर्वपूर्वविज्ञानं यः आकारः सः उत्तरविज्ञाने प्रतीयते
पूर्वविज्ञानं कदाचित् अस्ति तत् इतः परं किञ्चित् दुर्निरूपता अस्ति सम्यक् वक्तुं न शक्यते अत्र किञ्चित् तत्र क्लेशः अस्ति एव इतः परम् एतावत्पर्यन्तं सः सम्यक् निरूपयति इतः परं क्षणिकविज्ञानस्य किं स्वरूपम् इति पृष्टे तत्र सोऽपि पतिष्यति परन्तु कथञ्चित् वक्तव्यम् इति कृत्वा पूर्वपूर्वविज्ञानस्य आकारः उत्तरोत्तरविज्ञाने प्रतीयते पूर्वपूर्वं विज्ञानम् उत्तरोत्तरविज्ञानस्य कारणम् इत्येवं निरूपयन्ति तत्र अनाद्य अविद्या वासना वर्तते तद्वशात् ज्ञाने एतादृशविषयाकारता प्रतीयते पश्यन्तु अनादौ हि संसारे बीजाङ्कुरवत् विज्ञानानां वासनानां च अन्योन्यनिमित्तनैमित्तिकभावेन वैचित्र्यं न विप्रतिषिध्यते इति वैचित्र्यं न विप्रतिषिध्यते इत्युक्ते वैचित्र्यं न निराक्रियते अस्माभिः वैचित्र्यम् अङ्गीक्रियते ज्ञानस्य संसारे अनादौ संसारे अनादिवासना वर्तते तर्हि अनादिवासनावशात् उत्तरोत्तरज्ञानानि जायमानानि भवन्ति एतादृशम् एतत् समानाकारं ज्ञानं तव पूर्वमपि उत्पन्नं तज्जन्यमिदमिति स्वीक्रियताम् कदा प्रथमतः उत्पन्नम् इति न वक्तव्यं संसारस्य अनादित्वात् तर्हि अनादौ संसारे अन्योन्यनिमित्तनैमित्तिकभावेन वैचित्र्यं न विप्रतिषिध्यते एवम् अन्योन्यनिमित्तनैमित्तिकभावः इदानीन्तनज्ञानम् क्षणे उत्पत्स्यमानस्य ज्ञानस्य कारणं तच्च अग्रिमक्षणे इत्येवं रीत्या एवम् अनिशं प्रवहति ज्ञानधारा इति वक्तव्यं तत्र वासना नाम अविद्या एव अविद्या इति वासना इति एक पर्यायपदमिव प्रयुज्यते अत एव किं भवति बौद्धमते ज्ञानं मोक्षकाले ज्ञानं शुद्धं भवति मोक्षकाले ज्ञानं शुद्धं भवति इत्यस्य अर्थः स्वमात्रविषयकं भवति ज्ञानं स्वप्रकाशं तेषां मते इदं क्षणिकविज्ञानमस्ति किल तत् स्वप्रकाशं स्वप्रकाशेन ज्ञानेन विषयस्य सम्बन्धो वक्तव्यः विषयप्रतीत्यर्थं विषयस्य प्रतीतिनिर्वाहाय स्वप्रकाशस्य ज्ञानस्य विषयस्तु न स्वप्रकाशः खलु तर्हि स्वप्रकाशपदार्थकः ज्ञानं क्षणिकविज्ञानं स्वप्रकाशं स्वप्रकाशस्य ज्ञानस्य विषयेण सह सम्बन्धं विना विषयप्रकाशकत्वं न वक्तुं शक्यते कः सम्बन्धः इति पृष्टे दुर्निरूपता आगता तर्हि किं कर्तव्यं ज्ञानमेव विषयः इति स्वीकर्तव्यम् इदानीं ज्ञानस्यैव आकारविशेषः विषयो नाम इति स्वीकर्तव्यं ज्ञानस्य आकारविशेषः विषयो नाम इति यदा स्वीक्रियते तर्हि ज्ञानस्य स्वप्रकाशतामात्रेण विषयस्यापि प्रकाशः निर्वोढुं शक्यते इति बौद्धप्रक्रिया तर्हि अस्तु अस्मिन् ज्ञाने विषयाकारता कथमागता अनादिवासनया आगता इतः परं तर्हि अस्माभिः किं कर्तव्यम् इत्युक्ते वासनोच्छेदाय यत्नः कर्तव्यः तत् कथम् इत्युक्ते सर्वं क्षणिकं शून्यं शून्यम् एवं चिन्तनं कर्तव्यं शून्यं शून्यम् इति चिन्तनं सर्वेषामपि इष्टं बाह्यार्थशून्यं बाह्यार्थशून्यम् इत्यर्थः विज्ञानवादी अपि तत्र चतुर्विधा भावना बुद्धेन उक्ता क्षणिकं क्षणिकं दुःखं दुःखं शून्यं शून्यम् इतोपि एकमस्ति किम् अस्ति स्मृतं चतुर्विधा भावना शून्यं शून्यम् इति कथं विज्ञानवादिना कथं वक्तुं शक्यते इत्युक्ते बाह्यार्थशून्यम् इति अभिप्रायेण एवं भावना यदा क्रियते तादृशभावनाजन्यसंस्कारः यदा दृढो भवति तदानीम् इयम् अविद्या निवर्तते अविद्यायां निवृत्तायां का तव स्थितिः इत्युक्ते त्वं कः क्षणिकविज्ञानमेव खलु का तव स्थितिः इत्यस्य कोऽर्थः त्वं कः क्षणिकविज्ञानमेव तस्य तत् स्वविषयकतां भजते स्वविषयकतां भजते इत्युक्ते तत् नूतनं न ज्ञानस्य स्वप्रकाशत्वम् उक्तं खलु इदञ्च ज्ञानस्य स्वप्रकाशत्वं स्वविषयकत्वमेव बौद्धमते अस्माकं मते ज्ञानस्य स्वप्रकाशत्वम् उच्यते तत् स्वविषयकत्वरूपं न तत्रैव निष्कर्षः कृतः अनपेक्षत्वम् इत्येवं स्वविषयकत्वं न परन्तु बौद्धैः किं कृतं स्वप्रकाशत्वं स्वविषयकत्वरूपं स्वीकृतं तर्हि ज्ञानं स्वप्रकाशं नाम स्वविषयकम् इत्यर्थः एवञ्च ज्ञानस्य स्वविषयकता न नूतनतया आविष्कर्तव्या ज्ञानं स्वविषयकमेव किं भवति अनाद्य अविद्यावासनया अन्यमपि कञ्चन आकारं विषयीकरोति
अयमेव संसारः। यदि यावत्पर्यन्तं विषयीकरोति तावत्पर्यन्तं संसारो वर्तते। यदा अविद्या नष्टा एतादृशभावनया ततः परं ज्ञानं स्वमात्रविषयकं भवति, न तु आकारविषयकम्, आकारविशेषविषयकं न भवति। एवञ्च आकारविशेषविषयकत्वं विना इदं क्षणिकविज्ञानं स्वमात्रविषयकं सत् अनुवर्तते। तस्य उच्छेदो नास्ति, धारायाः उच्छेदो नास्ति। क्षणिकं चेत् उच्छिन्नम् इति न। धारा यद्यपि प्रतिव्यक्ति उच्छिन्नमेव, व्यक्तिभेदेन तत् न तिष्ठति, तत्तद्व्यक्तीनाम् उच्छेदे सत्यपि धारायाः प्रवाहस्य उच्छेदो नास्ति खलु। तर्हि प्रवाहसन्ततेरुच्छेदाभावात् तत्र अविच्छिन्नसन्तति स्वविषयकज्ञानपरम्परायाः अनुवृत्तिरेव मोक्षः। स्वमात्रविषयक आकारविषयकत्वं विना एवं परम्परा अनुवर्तते मोक्षः इति एवं ज्ञातव्यं। तदा तत्र बौद्धप्रक्रिया सम्यक् ज्ञाता चेत् किञ्चित् सुखं भवति। अनन्तरं तद् खण्डनं कुर्मः। तथा ज्ञातव्यं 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 विवेकः कर्तव्यश्चेदपि तस्य मतं सम्यक् अवगन्तव्यं। बौद्धो तत्र बौद्धेन उक्तमेव त्वयापि उच्यते इत्युच्यमाने तथा न इति वक्तुं विवेकः अपेक्षते खलु। अन्यथा सर्वं तदेव इति भ्रमो भवेत्। अपि च अन्वयव्यतिरेकाभ्यां वासनानिमित्तमेव ज्ञानवैचित्र्यम् इत्यवगम्यते। इति वासनानिमित्तमेव ज्ञानवैचित्र्यम् इति कथम् अवगम्यते? अन्वयव्यतिरेकाभ्यां ज्ञानस्य वैचित्र्ये किं कारणं? वासनैव इत्यत्र किं प्रमाणम् इत्युक्ते अन्वयव्यतिरेकाभ्याम् अवगम्यते। न न अविद्यापि एका क्षणिकविज्ञानात्मिका एव, अतिरिक्ता न स्वीकर्तव्या। स्वप्नादिषु अन्तरेणाप्यर्थं वासनानिमित्तस्य ज्ञानवैचित्र्यस्य उभाभ्यामपि आवाभ्याम् अभ्युपगम्यमानत्वात् अन्तरेण तु वासनाम् अर्थनिमित्तस्य ज्ञानवैचित्र्यस्य मया अनभ्युपगम्यमानत्वात् तस्मादप्यभावो बाह्यार्थस्य इति। स्वप्नादिषु अन्तरेणाप्यर्थम् अर्थं विनापि स्वप्नस्थले अर्थं विनापि वासनानिमित्तस्य ज्ञानवैचित्र्यस्य उभाभ्यामप्यावाभ्याम् अभ्युपगम्यमानत्वात् इति। स्वप्ने कथं विचित्राणि ज्ञानानि उत्पद्यन्ते? सन्निकर्षवशाद् वा अनुमानवशाद् वा? न उत्पद्यन्ते तावदेव। वासनावशात् इत्येव समाधानं चेत् बहिरपि तदेव अस्ति, बहिरपि तदेव अस्ति। स्वप्नादिषु अन्तरेणाप्यर्थं वासनानिमित्तस्य ज्ञानवैचित्र्यस्य उभाभ्यामपि आवाभ्याम् अभ्युपगम्यमानत्वात् स्वाप्निकज्ञानवैचित्र्ये किं कारणम् इत्युक्ते वासना इति वक्तव्यं। तर्हि बहिरपि तदेव अस्ति इति। तस्मादप्यभावो बाह्यार्थस्य। किमर्थं गुरुभूता बाह्यार्थकल्पना इति। अस्तु, अत्र समापयामः। ओम सत्यं